कला, योग का अद्भुत ज्ञान। तेलंगाना राज्ये अद्य सायं यावत् समाप्यते निर्वाचनप्रचारः। ऊनविंशत्यधिकैकशतासनेभ्यः नवम्बर् मासस्य 30 दिनाङ्के भवेत् मतदानम्। प्रचाराय अद्य अन्तिमदिवसे भाजपा कांग्रेस बीआरएस दलानि समेत्य अन्यदलानां प्रमुखप्रचारकाः करिष्यन्ति जनसभाः। कर्नाटक प्रशासनम् अद्य निर्वाचनायोगस्य समक्षे तेलंगानाराज्यस्य समाचारपत्रेषु स्वीयोपलब्धीनां प्रचारविज्ञापनविषये प्रत्युत्तरं प्रस्तोष्यति। आयोगेन एतानि विज्ञापनानि आचारसंहितायाः उल्लङ्घनमिति उक्तम्। सिल्क्यारा सुरङ्गमार्गे बद्धान् 41 श्रमिकान् निष्कासयितुं खननस्य कार्यमनुवर्तते। प्रधानमन्त्री नरेन्द्रमोदी उक्तवान् यत् श्रमिकाणां साहाय्ये पूर्णप्रयासाः विधीयन्ते। गोवाराज्ये 54तमस्य अन्ताराष्ट्रिय भारतीय चलच्चित्र महोत्सवस्य अद्य समापनम्। गोल्डन पीकॉक पुरस्कारस्य भवेत् घोषणा। सममेव हॉलीवुड अभिनेत्रे निर्मात्रे च माइकल डगलस इत्यस्मै सत्यजित् रे पुरस्कारः। इस्राएल हमासयोः गाजा क्षेत्रे संघर्षविरामस्य दिवसद्वयवर्धनाय सहमतिः। बन्धकानां भवेत् अधुना मुक्तिः। संयुक्तराष्ट्रमहासचिवः कृतवान् प्रशंसाम्। गुवाहाट्याम् अद्य भारत ऑस्ट्रेलिया दलयोः मध्ये क्रीडिष्यते तृतीया T20 स्पर्धा। श्रृङ्खलायाः स्पर्धाद्वये भारतीयदलस्य जयः। अद्य श्रृङ्खलां जेतुं क्रीडेत् भारतीयदलम्। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् GD न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। तेलंगाना विधानसभा निर्वाचनार्थम् अद्य प्रचारपरम् अन्तिमं दिनमस्ति। दिनद्वयात् परम् अर्थात् नवम्बर् मासस्य 30 दिनाङ्के तत्र मतदानम् आयोजितं स्यात्। एवम् अद्य सर्वेभ्यः राजनीतिकदलेभ्यः स्वस्वप्रचारार्थम् अन्तिमः अवसरः अस्ति। अद्य तावत् शासनारूढं बीआरएस इति दलं बीजेपी कांग्रेस दले च समेत्य सर्वाणि अपि दलानि स्वस्वनेतृवर्गोपस्थितिपुरस्सरं निरन्तरं विशेषप्रचाराभियानं कर्तुं सिद्धानि सन्ति। इतः प्राक् ह्यः प्रधानमन्त्रिणा जनसभाक्रमे आरोपितमासीत् यत् तेलङ्गानाराज्यस्य नाशाय दलद्वयं नाम कांग्रेस दलम् अथ भारतराष्ट्रसमितिदलं च समानरूपेण दोषित्वं भजतः। तेन तत्र सबलमुक्तं यत् आदिवासीसमुदायस्य अथ च अनुसूचितजनजातिसमुदायस्य शक्तिसंवर्धनार्थं भाजपा इत्येतत् दलमेव सर्वात्मना कार्यरतमस्ति इति। तेन एतदपि उक्तं यत् भाजपा दलसङ्घट्यमाने प्रशासने पश्चवर्तीवर्गीयः एव मुख्यमन्त्री भवेदिति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः तिरुपतौ भगवतः वेङ्कटेश्वरस्य दर्शनं पूजनं च कृतवान्। मन्दिरप्रशासनस्य आचार्यः वैदिकपद्धत्या परम्परागतरूपेण च पूजां सम्पादितवान्। प्रधानमन्त्री नरेन्द्र मोदी एक्स इत्याख्ये सामाजिकान्तर्जालपटले सन्दिष्टवान् यत् तिरुमाला इत्यत्र अहं 40,000,000,000 भारतीयेभ्यः स्वास्थ्यसमृद्धिकल्याणानि च अहं प्रार्थितवान्। वस्तुतः ह्यस्तनी तिरुपतिमन्दिरयात्रा प्रधानमन्त्रिणः चतुर्थी यात्रा आसीत्। 14,200तमाब्दतः प्रधानमन्त्री नरेन्द्र मोदी तिरुपति तिरुमाला देवस्थानस्य त्रिवारं 14,200तमवर्षस्य अक्टोबर् मासे, सप्तदशाधिक-200तमस्य वर्षस्य जनवरी मासे अथ जून् मासे, ऊनविंशत्यधिक-20शततमस्य वर्षस्य जून् मासे भगवतः वेङ्कटेश्वरस्य दर्शनार्थम् आगतवान् इति। प्रधानमन्त्री नरेन्द्र मोदी हैदराबादनगरे ह्यस्तने कोटिदीपोत्सवे सम्मिलितः अभवत्। अस्मिन् अवसरे प्रधानमन्त्री उक्तवान् यत् प्रत्येकं दीपः आस्थायाः समृद्धेः च प्रतीकभूतः अस्ति। सः उक्तवान् यत् दीपाः विकसितम् आत्मनिर्भरं भारतं निर्मातुम् अस्माकं मार्गप्रदर्शनं कुर्वन्ति।
प्रधानमन्त्रिणा उक्तं यत् अस्माकं प्रशासनं विकासं रिक्थं च सम्मानीय अग्रे चलितुं प्रेरणया सह कार्यं करोति। तेन उक्तं यत् शीघ्रमेव अयोध्यायां भगवतः श्रीरामस्य भव्यमन्दिरस्य अपि निर्माणकार्यं समाप्यते। आज जब हम आने वाली सदियों का भविष्य लिखने जा रहे हैं, तब हमें भारत के आत्मविश्वास को फिर नई बुलंदी लेनी है। इसलिए हमारी सरकार विकास भी और विरासत भी इस प्रेरणा के साथ काम कर रही है। आज देश अपने पावन धामों, अपने संतों, ऋषियों, तपस्वियों को सम्मान दे रहा है। केदार धाम हो, काशी विश्वनाथ हो, उज्जैन महाकाल हो, हर धाम के विकास पर बल दिया जा रहा है। और अब तो बस कुछ ही दिनों का इंतजार बाकी है। अयोध्या नगरी में भगवान राम का भव्य मंदिर बस पूरा ही होने वाला है। प्रधानमंत्री नरेंद्र मोदी हैदराबादस्य अमीरपेट गुरुद्वारं सम्प्राप्य शिरोनमनं विहितवान्। ध्यातव्यमस्ति यत् सिक्खजनानां प्रथमगुरोः गुरुनानकदेववर्यस्य ह्यः 54,500तमी जन्मजयन्ती आसीत्, या प्रकाशपर्वत्वेन समाचर्यते। उत्तराखण्डराज्यस्य सिल्क्यारा सुरङ्गमार्गे बद्धानां 41 श्रमिकाणां साहाय्योद्धारकार्यविषये प्रधानमन्त्री नरेंद्र मोदी उक्तवान् यत् प्रशासनं साहाय्यदलानि च सम्मिल्य प्रयासान् कुर्वन्ति। प्रधानमन्त्री बद्धानां श्रमिकाणां कृते प्रार्थनायै आह्वानं कृतवान्। कर्नाटक प्रशासनम् अद्य निर्वाचनायोगस्य समक्षे तेलङ्गानाराज्यस्य समाचारपत्रेषु स्वीयोपलब्धीनां प्रचारविज्ञापनविषये प्रत्युत्तरं प्रस्तोष्यति। आयोगेन एतानि विज्ञापनानि आचारसंहितायाः उल्लङ्घनम् इति उक्तमासीत्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः ह्यः पारादीपे पारादीप जलपोत प्राधिकरणेन आयोजिते बोयिताबन्दना समारोहे सम्मिलिता अभवत्। राज्यस्य प्राचीनं वैभवशाली सामुद्रिक-इतिहासं संस्मरणे ओडिशाराज्ये प्रतिवर्षं बोयिताबन्दना समारोहम् आमान्यते। अस्मिन् समारोहे नौकायाः पूजनं भवति। पारादीप जलपोतस्य निर्माणानन्तरं तत्र गम्यमाना प्रथमराष्ट्रपतिः द्रौपदी मुर्मुः अस्ति। वाराणसी नगरे देव दीपावली पर्व आचरितं गतं। तत्र न केवलं गङ्गानद्याः घट्टादिकम् अपि तु सम्पूर्णं नगरमेव अलङ्कृतं दरीदृष्टम्। यः घट्टेषु मृत्तिकादीपाः अपि बहवः प्रज्वलिताः आसन्। एतस्मिन् अवसरे सायम् आयोजिते गङ्गा नीराजनकाले 70तः अपि अधिकदेशानां राजदूतादीनाम् उपस्थितिः दृष्टिं गता। तैः तत्र आयोजितानां सांस्कृतिककार्यक्रमाणां साक्षित्वमपि निर्व्यूढम्। ध्यातव्यमस्ति यत् देवदीपावली-दिने एव भगवान् विष्णुः मत्स्यावतारं गृहीत्वा पृथिवीं प्रलयात् उद्धारितवान्, तथा च अस्मिन्नेव दिने भगवान् शिवः त्रिपुरासुरनामकस्य राक्षसस्य अपि वधं कृतवान्। एतस्मादेव हर्षकारणात् देवाः देवदीपावलीपर्व आचरितवन्तः इति। ओडिशा-राजधान्यां भुवनेश्वरे कार्तिकपूर्णिमावसरे बोयिताबन्दना इत्युत्सवः आचरितं गताः। जनाः नदीतीरे नौका निर्माणपुरस्सरं दीपप्रज्वालनपरं पर्व आचरितवन्तः। तावत् ह्यः जनाः प्रातःकाले उत्थाय नदीस्नानं कृतवन्तः। एषः उत्सवः समुद्रसम्बद्धायाः परम्परायाः भागः अस्ति, यः कलिङ्गगतेतिहासस्य नाम समुद्रसम्बद्धव्यापार इतिहासस्य प्रमाणरूपेण आचर्यते। इस्राएल हमास इत्येतयोः मध्ये संघर्षविरामः 2 दिवसौ यावत् पुनरपि वर्धनीयः इत्यस्मिन् विषये पक्षद्वये सहमतिः जाता। कतरदेशस्य विदेशमन्त्रालयस्य प्रवक्तुः माजिद अल अंसारी इत्यस्य सामाजिकसञ्चारपटले लिखितसन्देशः अस्ति यत् क्षेत्रे इस्राएल हमासयोः संघर्षविरामः दिनद्वयाय वर्ध्यते, येन बद्धजनान् निर्मोक्ष्यते। कतरदेशः इस्राएल हमासयोः मध्ये संवादे मध्यस्थतां स्थापयति। सूत्रानुसारम् इयं घोषणा अमेरिकादेशस्य विदेशमन्त्री एंटनी ब्लिंकन इत्येतेन पक्षतः सोमवासरे कतरस्य प्रधानमन्त्रिणा सह संवादानन्तरं समक्षमागता आसीत्।
इस्राएल् पक्षतः संघर्षविरामस्य अग्रे सारणस्य तत्कालपुष्टिः अधुना यावत् न अभवत्, परं संयुक्तराष्ट्रमहासचिवः एण्टोनियो गुटेरेसः इयं घोषणा प्रशंसितवान्। संघर्षविरामस्य 3 दिवसेषु हमासेन 17,100 फिलिस्तीनबन्धकानां स्थाने केवलं 58 बन्धकाः एव निर्मुक्ताः। चीनदेशे श्वसनरोगयुक्तानां रोगिणां संख्या निरन्तरं वर्धमाना अस्ति। चीनदेशे उत्पन्नस्य अस्य नूतनस्य रोगस्य विषये विश्वे बहवी चर्चा जायमाना अस्ति। एतेन रोगेण बालकाः अधिकतया प्रभाविताः भवन्ति इति आलक्ष्यमाणमस्ति। चिकित्सालयेषु वर्धमानः जनसमूहः चिन्ताजनकः विषयः तत्र जातः अस्ति। एतस्मिन् विषये चीनदेशात् विस्तृतं प्रतिवेदनं प्रेषितं भवेत् इति विश्वस्वास्थ्यसङ्घटनस्य आग्रहः अपि प्रकाशम् आयातः। यद्यपि चीनदेशे एषु दिवसेषु प्रसृते एतस्मिन् रोगे न कश्चन नूतनः असामान्यः वा विषयः दृश्यते इत्यपि विश्वस्वास्थ्यसङ्घटनस्य वक्तव्यमस्ति। एतन्मध्ये वर्धमानस्य श्वसनरोगस्य कारणात् कोरोनासम्बद्धाः नियमाः अपसारिताः एव इति चीनदेशेन घोषितमस्ति। पश्चिमाफ्रीकीयदेशस्य सियेरा लियोन् इत्यस्य राजधान्यां फ्रीटाउन् इत्यत्र सैन्यस्थात्रेषु आक्रमणानन्तरं प्रतिषेधः तत्र स्थापितः अस्ति। सियेरा लियोनस् देशस्य राष्ट्रपतिः जूलियस् माडा बायो इत्यसौ अस्मिन् विषये घोषणां कृतवान्। तत्रत्यः राष्ट्रपतिः उक्तवान् यत् राजधान्यां फ्रीटाउन् इत्यत्र एकस्मिन् सैन्यस्थात्रे आक्रमणमभवत्। तत्र सुरक्षाभियानम् अन्वीक्षणं च प्रचाल्यते। गुवाहाट्याम् अद्य भारत ऑस्ट्रेलिया दलयोः मध्ये क्रीडिष्यते तृतीया T20 स्पर्धा। अद्य शृङ्खलां जेतुं भारतीयदलं क्रीडेत्। ध्यातव्यमस्ति यत् भारत ऑस्ट्रेलिया दलयोः मध्ये 20-20 शृङ्खलायाः द्वितीयस्पर्धा भारतेन 44 धावनाङ्कैः विजिता आसीत्। अनेन जयेन सह भारतीयदलं 5 स्पर्धानां शृङ्खलायां स्पर्धाद्वयविजयपुरस्सरम् अग्रत्वं भजते। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।